मुखाद्विर्जायतः अग्नैवेद्यं हरिः ओं नाभ्या आसीदन्तरिक्षगुं श्रेष्णोदेवः समवर्तताभ्यां भूमिर्दिशः श्रोतार्तथा लोकान् अकल्पयन्नः नैवेद्यान्तत्रयाचमनीयं जलं समर्पयामि। ॐ यत् पुरुषेण हविषा देवाय क्यवतन् वतन् वसन्तो शासिताज्ञं गृहीश्वरद्धविः मुखबाधताम्बुलान् समर्पयामि। त्रिप्रदक्षिणा हिरण्यगर्भगर्भस्थं हेमबीजं विभावस आनन्दकुलप्रदतः शान्तिं प्रयच्छ मे। अत्प्रदक्षिणां यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि पृच्छन्त प्रदक्षिणायां पदे पदे। अत प्रार्थितः नीलाम्बुजगश्यामकोमलाङ्गं सीता समारोपितवामभागं पाणौ महासायकचारुचापं राम रामं रघुवंशनाथम् अतुलितबलधामं हेमशैलावधेहं धनुजवनकृशानं।